व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरणशिवः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यमिति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। अद्य पुनरपि भुवादिधातुमिति सूत्रविषये विचारः प्रवर्तते। पूर्वदिने तत्र प्रथमभावग्रहणं च इति वार्तिकस्य तत्रस्य भाष्यस्य च व्याख्यानं जातमासीत्। अर्थात् तत्र भाववचनं धातुः इति पक्षे प्रथमभावग्रहणं करणीयं भवति। प्रथमं यो भावम् आह कुतः पुनः प्राथम्यं किं शब्दतः अर्थतः किंचातः यदि शब्दतः सनादीनां धातुसंज्ञा न प्राप्नोति पुत्रीयति वस्त्रीयति अर्थतः सिद्धा सनादीनां धातुसंज्ञा किन्तु स एव दोषः अर्थात् प्रत्ययान्तस्य तत् प्रत्ययस्य तत् धातुसंज्ञा प्राप्नोति। एवं एतस्मिन् पक्षे भाष्यकारः समाधाति एवं तर्हि नापि शब्दतः नापि अर्थतः किं तर्हि अविधानतः सुमध्यमे विधाने यः प्रथमं भावम् आह एवं रूपेण एतस्य व्याख्यानं कृतवान्। एतस्य व्याख्यां कैयटः नागेशभट्टश्च उभावपि कुरुतः। कथं क्रियते व्याख्याने एताभ्याम् उच्यते तावत्। प्रथम भावग्रहणं च इत्यस्य विषये कैयटः कथयति तदर्थ प्रत्यय परिहारः अयम्। अनेन प्रत्ययस्य धातुसंज्ञा न भविष्यत्यर्थः। यथा शिष्ये इत्यत्र तो शी इति धातु प्रथमं तत्र भावं कथयति तत्रैव ए प्रत्ययः द्वितीयं भावं करोति। अतः द्वितीयस्य भावस्य कथनात् शिष्य इत्यस्य धातुसंज्ञा न भवितुमर्हति इति एतस्य आशयः। पुत्रीयत इत्यत्र यत् उदाहरणं दत्तं नात्र प्रथम उच्चार्यमाणः पुत्रशब्दः भावम् आह तत्र पुत्रशब्दः प्रथमं भावं न कथयति। अत्र सनाद्यन्ता धातौ इत्यस्य प्रत्याख्याने अयं दोषः उपस्थापितः। यतोहि यत्र क्यजन्तः एव शब्दः तत्र क्रियां कथयति भावं कथयति। अतः अत्र प्रथमा भावः इत्यत्र क्यजन्तः एव प्रथमं भावम् आह तत्र अस्माद्यन्तो इत्यनेन धातुसंज्ञा भवति। अयं विचारः यः आगतः यत् प्रथम भावग्रहणं च इत्यनेन एव सनद्यन्ता धातुः इत्यस्यापि प्रत्याख्यानं भवति। यतोहि सर्वेपि प्रथममेव भावं कथयन्ति सनादयः अतः तत्र दोषः न भवति। अनेन धातुसंज्ञास्य प्रथमः आद्यः भावः अप्रथमेनापि क्यच अभिधीयते। यद्यपि अत्र पूर्वं पुत्र इति शब्दः क्यच इति द्वितीयः तथापि क्यचा एव अत्र प्रथमः भावः विधीयते न तु द्वितीयः। शिष्य इत्यत्र तु प्राप्नोति अत्र तु द्वितीयः भावः भवति। स्वार्थिकेन प्रत्ययेन प्रथमः भावः अवधीयतः न द्वितीयः अतः अत्रापि प्राप्नोति शिष्य इत्यत्र। यतोहि अत्र
शिंगिति धातुना तत्र भावः अभिधीयते। तस्मात् यः कृतः प्रत्ययः स अन्यं भावं न विदधाति अपितु प्रकृत्यर्थमेव प्रकृत्यर्थः यः भावः तमेव भावं ए प्रत्ययोऽपि बोधयति। अतः सोऽपि प्रथमः भावः इति भवति। अतएव उच्यते कैयटेन स्वार्थिकेन प्रत्ययेन प्रथमः एव भावः विदितेन द्वितीयः। अभिधानतः यतु च अभिधानतः तत्र करणीयम्। अभिधानतः इत्यस्य किं तात्पर्यम्? अन्येन अनभिहितं भावं या असह धातु शिष्य इत्यतु प्रकृत्यभिहितं भावं प्रत्ययः आ इति न तस्य धातुसंज्ञा प्रवृत्ति। यथा प्रथमम् अयं राजानं पश्यत् इत्यस्य अर्थः यत् अन्येन अदृष्टं पश्यति। कश्चित् अन्यः तं राजानं तस्मात् पूर्वं न दृष्टवान् इति तस्य प्रथमदर्शनं भवति। तथैव अत्रापि यः स्वयमेव आत्मानं प्रथमम् उपस्थापयति सः प्रथमः भावः कस्य द्वितीयः यदा कथयति तदा द्वितीयकथनं तस्य भवेत्। यथा प्रथमम् अयं राजानं पश्यति इत्यस्य अर्थः यत् अन्येन अदृष्टं पश्यति तथा इहापि प्राथम्यम् अभिधान क्रियापेक्षम् आश्रियते। प्राथम्यं क्रियापेक्षम् अभिधानम् अपेक्षते। अन्येभ्यः भावाभिधायिभ्यः यः प्रथमं भावम् आह। यदा तत्र अन्ये भावाभिधायिनः सन्ति तेषु मध्ये यः प्रथमं भावं कथयति तस्य तात्पर्यं वर्तते। अन्येन तत्र प्राथम्यम् अभिधान क्रियापेक्षम् अन्येभ्यः भावाभिधाभ्यः यः प्रथमं भावम् आह। अत्र सुमध्यमे विधाने यः प्रथमं भावः इत्यस्य किं तात्पर्यं भवति इत्यस्य तात्पर्यं कैयटः कथयति। द्वौ शब्दार्थपक्षौ दुष्टत्वात् परित्यज्य उपादीयमानम् अभिधानं मध्यमम्। यदा द्वौ शब्दार्थपक्षौ वर्तेते दुष्टत्वात् परित्यज्य उपादीयमानं यत् अभिधानम् उपादीयम् अत्र ग्रहण योग्यं यत् अभिधानं तद मध्यमम् उच्यते। तदेव निर्देशस्वात् शोभनत्वेन विशेष्यते। तदेव अभिधानं निर्दोषत्वात् अर्थात् दोषरहितत्वात् शोभनत्वेन उचितत्वेन विशेष्यते क्रियते इत्यर्थः। चिकीर्षति इत्यत्र करोति इत्यर्थोपसर्जनाम् इच्छाम् अन्येन अनभिहितां सन् प्रत्ययः। अत्र चिकीर्षति इत्यत्र किमस्ति? क्री धातुः तत्र स्वकीयं भावं कथयति किन्तु करोत्यर्थोपसर्जनम् सर्जनाम् इच्छाम् अन्येन अनभिहिताम् अन्येन तत्र अभिहिता नास्ति तस्य कथनं सन् प्रत्ययः सन् प्रत्ययः इति प्रवर्तते धातुतः तस्य धातुसंज्ञा भवितुमर्हति। अत्र पक्षे यथा शिष्य इत्यस्य प्रत्ययस्य धातुसंज्ञा न भवति किन्तु एतस्मिन् पक्षे यथा तत्र शिष्य इत्यस्य प्रत्ययस्य धातुसंज्ञा न भवति तथैव स्वार्थिकानाम् अयादिमनामपि न प्राप्नोति यथा गोपायति कामयति इत्युक्तम्। अतः तेषां धातुसंज्ञा विधानाय तत्र सनाद्यन्ता धातवः इति सूत्रस्य पाठः करणीय एव। एवं तत्र स्फुटं विचारं प्रस्तुतवान् कैयटः। नागेशभट्टश्चापि तथैव समर्थितवान्। तस्य कश्चन भिन्नः विचारः एतस्मिन् विषये नासीत्। अग्रे भाष्यकारस्य कथनं वर्तते ये भाव वचने धातौ दोषाः ते क्रियावचनेऽपि तत्र तयोः परिहारः। अधुना द्वौ पक्षौ समाश्रितौ एकः क्रियावचनो धातुः अपरः भाववचनो धातुः। भाष्यकारः कथयति तत् क्रियावचनो धातुः इति वा भवतु भाववचनो धातुः इति वा भवतु पक्षः। अत्र ये दोषाः भाववचनो धातुः इति विषये दीयन्ते तैव क्रियावचनेऽपि भवन्ति। भाववचनः धातुः इति पक्षे
ये परिहाराः कथिताः तयेव परिहाराः क्रियावचनो धातु इति पक्षे भवन्ति। अतः किं करणीयम्? उभौ अपि तत्र स्वरूप विशेषौ लक्षणौ स्वरूप तत्र लक्षणयोः स्वरूप विशेषो भवति। तर्हि किं करणीयम् एतस्मिन् विषये? तदर्थ प्रत्ययप्रत्ययाश्रयं च प्रथम भावग्रहणं च सिद्धं तु नित्य शब्दादि च केवलं प्रथम भावग्रहणोपरि प्रथम क्रियाग्रहणं च एते तत्र विचाराः अत्र समागताः। एते विचाराः तथैव क्रियावचनो धातु इति पक्षे भवन्ति। तर्हि किं करणीयम्? एतस्य विषये उच्यते तत्र इदम् अपरिहृतम् अस्ति भवति विदितीनां धातुत्वम्। एतेषां परिहारः अधुनापि न भवति। यत् अस्य विद्यते भवतीनां धातुसंज्ञा करणीया न वा करणीया। यतो अत्र काचन स्पन्दः न भवति। स्पन्दाभावात् एतेषां क्रियात्वं न स्यात्। अत्र उच्यते भाष्यकारेण तस्य परिहारः भवतु काम पुनः क्रियां भवान् मत्वा आह अस्ति भवति विद्यतीनां धातुसंज्ञा प्राप्तो। पूर्वं प्रश्नः भवति क्रियायाः किं स्वरूपं भवान् स्वीकरोति। यत् स्वरूपं मत्वा अस्ति भवति विद्यतीनां धातुसंज्ञा न भवितुमर्हति इति भवतः कथनं वर्तते। उच्यते तत्र कारकाणां क्रियायाम् अन्वयः भवति। क्रियान्वित्वं कारकत्वम् अथवा क्रियाजनकत्वं कारकत्वम् इति पक्षे। तत्र यद् वाक्यं वर्तते वाक्यघटकाः ये शब्दाः सन्ति तेषां मुख्यक्रियायाम् अन्वयः भवति। यथा किं यद् देवदत्तः कंसपात्रां पाणिना ओदनं भूति। अत्र देवदत्तः कर्तृत्वेन विवक्षितः, कांस्यपात्राम् अधिकरणत्वेन विवक्षितः, पाणिना इति करणत्वेन विवक्षितः, ओदनम् इति कर्मत्वेन विवक्षितः भूति क्रिया। एवमस्ति अत्र यत्तत् शब्दाभ्यां किं क्रियते? कारकवैचित्र्यस्य तत्र प्रदर्शनं क्रियते, निदर्शनं क्रियते। अतएव कैयटः प्रतिपादे यत्तत् लक् शब्दाभ्यां कारकवैचित्र्यं निदर्श्यते। अत्र क्रियांशस्य प्राधान्येपि न तात्पर्यविषयः सर्वनाम्नां गुणपारमर्शकता च दृष्टः। अतः तत्तद् व्यापाराविष्टकारकाण्येव ताभ्यां परामृश्यन्ते इति उच्यते। अत्र भाष्यकारः प्रतिपादयति अत्र न भूमः कारकाणि क्रिया भवन्ति इति रीत्या एतेषां तत्र कारकाणां क्रियात्वं न सिद्धं। किं तर्हि कारकाणां प्रवृत्तिविशेषः क्रिया तत्र भिन्ना भवति। काचा क्रिया? कारकाणां विशेष प्रवृत्तिविशेषः, कारकाणां प्रवृत्तिविशेषः सा क्रिया भवति। अन्यथा च कारकाणि शुष्कौदने प्रवर्तन्ते, अन्यथा च मांसोदने। अन्यथा अत्र किं स्यात्? यथा कारकाणि तत्र शुष्कौदने प्रवर्तन्ते इत्यस्य किं तात्पर्यम्? तात्पर्यं वर्तते शुष्कौदने मन्दप्रयासः भवति, मन्दप्रयत्नः प्रवर्तते। मांसौदने तत्र संवेगेन। यथा च भोजनक्रियाया क्रियाणां परस्परवैलक्षण्यात् प्रवृत्तिविशेषत्वं नैवम् अस्त्यादिना। अर्थात भोजन क्रियाणां परस्पर वैलक्षणात् प्रवृत्ति विशेषत्वम् अर्थात मंद प्रवृत्ति वेगेन प्रवृत्ति दृश्यते, तथा अस्यादि विषये नास्ति। एवं अत्र प्रश्न तत्र शब्दद्वयं समागतम्।
कारकाणि शुष्कौदने प्रवर्तन्ते अन्यथा च मांसौदने इत्यस्य तात्पर्य से उदाहरण से तत्र प्रवृत्ति कथम संजाता है इति सूच्यते। शुष्कौदने शाक द्विदलादिरहिते मांसादिरहिते केवल शुष्कौदने तत्र बुभुक्षुः प्रवृत्तिः तत्र वेगेन न भवति। मांसौदने इत्यत्र यत् अयं यः प्रयोगः कृतः भगवता भाष्यकारेण तत्र भगवता भाष्यकारेण किं तत्र एतैः मांसौदनः भगवता भाष्यकारेण तत्र मांसौदने इत्यत्र मांस इति शब्दः तत्र अर्थद्वयस्य बोधकः भवितुमर्हति। मांसं तत्र कस्यचित् जीवस्य अंशविशेषः इति वक्तुं शक्यते अथवा तत्र शाकप्रभृतीनां तत्र आक्षेपः तेन तत्र उपलक्षणत्वेन तस्य तेषां ग्रहणं कर्तुं शक्यते। अथवा येऽपि तत्र भिन्नप्रदेशवासिनः केचन एवं भूताः सन्ति ते मांसादिकं भक्षयन्ति कृत्वा तेषां क्षेत्रविशेषे मांसौदनस्य तत्र अतीव तत्र जिज्ञासायाः सत्त्वात् तथा भगवता भाष्यकारेण उदाहरणत्वेन तत्र दत्तं वर्तते। अन्यथा च मांसौदने अन्यथा नाम तत्र प्रवृत्तिः तेषां समुचिता दृश्यते। तो एवं अत्र विचारः कृतः भवति यत् कारकाणि क्रिया न भवन्ति अपि तु कारकाणां प्रवृत्तिविशेषः क्रिया भवति। एतस्मिन् विषये भाष्यकारः पुनः प्रतिपादयति यद्देवं सिद्धा अस्ति भवति विद्युतानां धातुसंज्ञा अर्थात् इत्थं वर्तते चेत् तर्हि अस्ति असधातोः भूधातोः वेदसत्तायां धातोरपि धातुसंज्ञा सन्ति। अन्यथा कारकाणि अस्तौ प्रवृत्ते अन्यथा हि म्रियतौ यतो हि कारकाणि अस्तौ प्रवर्तन्ते। अस्तौ इत्यस्य तात्पर्यं वर्तते तत्र सत्ता विषये प्रवर्तते। अन्यथा म्रियतौ मरण विषये प्रवृत्ति किम् एतस्य तात्पर्यम्? कैयटः एतस्य रूपं प्रतिपादयति अस्तौ आत्मभरण रूपा प्रवृत्ति म्रियतौ तत्याग रूपा। अस् धातोः तत् आत्मभरण रूपः प्रवृत्तिः दृश्यते। भरण नाम धारण आत्मधारणानुकूल व्यापारः अस् धातोः। एवं प्रत्ययस्य सन्निहितेषु साधनेषु उत्पत्तिः अवश्यं भावनी। एवं तत्र उत्पत्ति प्रभृत्य विनाशाच्च सत्तानुषंगात् अस्ति इति प्रत्ययस्य सन्निहितेषु साधनेषु उत्पत्तिः अवश्यं भावनी कदाचित् कृत्वाभावात्। कैयटः प्रतिपादयति यत् उत्पत्ति प्रभृत्या विनाश अर्थात उत्पत्ति कालादारभ्य विनाश काल पर्यन्तम तत्र सत्तानुषंगा सत्ताया संबंधात् अस्तीति प्रत्ययस्य सन्निहितेषु साधनेषु उत्पत्ति सन्निहितेषु संप्राप्तेषु साधनेषु तत्र उत्पत्ति दृश्यते। एवं कथम दृश्यते? अवश्यं भावनी सा उत्पत्ति अवश्यं भावनी भवत्येव अतः कदाचित् क्व अभावः कदाचित् कत्वाभाव एवं कदाचित् भवति सदैव भवति। प्रकर्ष प्रत्ययोपि दृश्यते। प्रकर्ष अर्थात तत्र अतिशय द्योतकः प्रत्ययोपि तस्मात् दृश्यते। अस्ति तराम विद्यते तराम भवति तराम एवं पिंगश्चित् सूत्रेण अतिशयार्थे तत्तमादि प्रत्ययः दृश्यन्ते। इत्थं प्रत्यय प्रकर्षोऽपि दृश्यते विद्यते तराम इह तत्र इत्थं
कैयटः एतस्य विचारं कथयति। अत्र प्रश्नः भवति यत् अस्ति विद्यते इदानीं तत्र कथं क्रियात्वं सिद्ध्यति। एतस्मिन् विषये तावत् भाष्यकारः ब्रवीति। भाष्यकारः तत्र निरुक्तभागं प्रदर्श्य ब्रवीति। षड्भावविकाराः भवन्ति। भावविकाराः क्रियाविकाराः इत्यत्र भवन्ति। इत्यास्मा वार्ष्यायिणी ऋषि कश्चन तद् तथा ब्रवीति। पूर्वं किं भवति? जायते अर्थात् उत्पद्यते। कस्यचित् वस्तुनः या क्रियायाः उत्पत्तिर्भवति, अनन्तरम् अस्ति सत्तायाः प्रतीतिर्भवति, अनन्तरं तत्र कश्चन तत्र विपरिणामः भवति। विपरिणमते अनन्तरं तद्वस्तु वर्धते, अतः वर्धते, अनन्तरम् अपक्षीयते, अनन्तरं विनश्यते। जायते, अस्ति, विपरिणमते, वर्धते, अपक्षीयते, विनश्यति इति एते षड् विकाराः भवन्ति। भावस्य क्रिया एते षड् विकाराः भवन्ति। तत्र अस्ति इति पठितः, अतः तस्यापि क्रियात्वं सिद्ध्यते। अथवा भावस्य सत्तायाः एते प्रकाराः भवन्ति। सत्ता एव अनेक क्रियात्मिका साधन संबंधात् अवसीयमान साध्य रूपा जन्मादि रूपतया अवभासते। कदाचित् जायते रूपेण सा सत्ता भासते, अस्तित्वेन, विपरिणमतेन, वर्धतेन, अपक्षीयते इत्यनेन तस्याः सत्तायाः प्रतीतिर्भवति। तो सत्तैव तत्र एव रूपेण प्रतीयते, जन्मादि रूपतया अवभाषते। कैयटः कथयति एते ये भावविकाराः एतासां निरूपणं निरुक्ते तत्र विशेषेण तत्र कथितं वर्तते। स्वरूप विशेषस्य विवेचनं तत्र वर्तते इत्यर्थः। भाष्यकारः कथयति सर्वथा स्थित इत्यत्र धातुसंज्ञा न प्राप्नोति बाह्यः एतेभ्यः तिष्ठति। उच्यते भाव विकार परिसंख्यानस्य अव्यापकत्वम् इत्यर्थः। अत्र व्यापकत्वं नास्ति। सर्वथा स्थिता इत्यत्र धातुसंज्ञा न प्राप्नोति। सर्वथा स्थिता अर्थात् न कश्चन अस्पन्दादिकं किञ्चित् अस्पन्दादिकं तत्र भवति। तर्हि किं करणीयम्? यदा स्पन्दत्वं नास्ति, चेष्टाहीनत्वं वर्तते, तदा कथं तस्य धातुसंज्ञा भवितुमर्हति इति प्रश्नः। एतस्मिन् विषये समादधाति नागेशभट्टः भाष्यकारः। एवं तर्हि क्रियायाः क्रिया निवर्तिका भवति। क्रिया एव क्रियायाः निवर्तिका भवति। कथं? द्रव्यं द्रव्यस्य निवर्तकं, यथा द्रव्यं द्रव्यस्य निवर्तकं भवति। एवमेव यथा तत्र उदाहरणं प्रदर्शयति। एवं हि कञ्चित् पृच्छति किम अवस्थो देवदत्तस्य व्याधिः इति प्रश्नः। अर्थात् देवदत्तस्य व्याधिः कदा समाप्तिं यास्यति इति प्रश्नः भवति। अत्र सः कथयति वर्धते, अर्थात् साम्प्रतं व्याधिः वर्धते। कश्चन कथयति अपक्षीयते, शरैश्चेतस्य तत्र तस्य अपक्षेपः भवति। अपरः स्थितः, तथैव स्थितः वर्तते। स्थित इत्युक्ते वर्धते अपक्षीयते च निवृत्तिर्भवति। तदा वर्धते इत्यस्यापि निवृत्तिर्भवति, अपक्षीयते इत्यस्यापि अर्थस्य निवृत्तिर्भवति। तो एवं अत्र क्रियायाः स्वरूपस्य उपस्थितिर्प्राप्नोति। अथवा नान्तरेण क्रियां भूतविषये वर्तमानाः कालाः त्यज्यन्ते। यावत् क्रियायाश्रयणं न भवति तावत् वर्तमानकालस्य, भूतकालस्य, भविष्यत्कालस्य एतेषां तत्र प्रतीतिरेव न स्यात्।
न अन्यत् यत् क्रियां न अथवा नान्तरेण क्रियां भूत भविष्यत् वर्तमानः कालः व्यज्यन्ते। अस्त्यादिभिरपि भूत भविष्यत् वर्तमानः कालः व्यज्यन्ते। अस्ति भवति विद्यति नाम एतैरपि क्रियाभिः तत्र भूत भविष्यत् कालः एतेषां व्यञ्जनं भवति। एतस्मिन् विषये कैयटः प्रतिपादयति क्रियान्तर धर्म समन्वयेन अस्त्यादीनां क्रियात्वं प्रतिपाद्यते। क्रियान्तर धर्मम् अन्वयेन अस्त्यादीनां अन्वयेन क्रियान्तरं धर्मं क्रियान्तरं धर्मं तत्र समवायेन अस्त्यादीनां सत्त्वात् तत्र तथा व्यवहारः दर्शितः। यद् भूतभविष्यवर्तमानः कालः व्यज्यन्ते अस्त्यादीनां भूत भविष्यत् वर्तमानकालाः व्यज्यन्ते इति उक्तम्। अनन्तरं तत्र समाधानम् अन्यत् समाधानं विदधाति आचार्यः तत्र भाष्यकारः। अथवा न अन्यत् पृष्ठे न अन्यत् आचर्यं तेन न भविष्यति न करोति अस्ति। अर्थात न अन्यत् पृष्ठे अन्यत् आख्ये यादृशः प्रश्न तादृशम् उत्तरम्। अन्यस्य तत्र अन्यस्य कृते प्रश्नः भवेत् अन्यच्च समाधानं भवेत् तत् उचितं नास्ति। यद्येवं क्रियावचनो एवं तत्र किं करोति इति प्रश्ने अस्ति इति तत्र भवति प्रयोगः। एवं अत्र पुनः क्षेपः भवति। अथ यद्यैव क्रियावचनः धातुः इत्येष पक्षः अथा भाववचनो इति किं गतम् एता सूत्रेण आहुषित अन्यतरस्मिन् पक्षे भूयः सूत्रं कर्तव्यम्। तात्पर्यम् इत्थं वर्तते यत् क्रियावचनो धातुः इत्येषः पक्षः पूर्वं समागतः अपरः पक्षः भाववचनः धातुः इति समागतः। तर्हि अनयोः पक्षयोः स्वीकारे सूत्रस्य स्वरूपं तत्र कथं सुरक्षितं भवेत्। तत् स्वरूपं तु तत्र न भवेत्। तर्हि एतदेव वचनं स्यात् क्रियावचनो धातु अथवा भाववचनो धातु स्यात्। तर्हि सूत्रस्य का आवश्यकता। भूयः सूत्रं कर्तव्यम् अन्यतरस्मिन् पक्षे भूयः सूत्रं कर्तव्यम्। अर्थात् सूत्रस्य तत्र स्वरूपं तत्र भिन्नं भवेत् इति प्रश्नः। यतो हि परिस्पन्दा परिस्पन्द रूपतया क्रियाभावयोः भेदेन उपन्यासः कृतः भवति। कथम् अत्र ग्रहणं करणीयम्। भाष्यकारः कथयति गतम् इत्यादि। अर्थात् एतत् सूत्रं भुवादियो धात्वा इति एतत् सूत्रं स्वीकरणीयमेव। कथम् अर्थव्यवस्था भवितुम् अर्हति अनयोः तत्र सूत्रस्य उच्यते अयम् आदिशब्दः अस्त्येव व्यवस्थायां वर्तते। अर्थात् अत्र प्रथमः आदिशब्दः यतो हि तत्र एवं वर्तते भुवादियो धातवः इति सूत्रे तत्र भुवादि इत्यत्र समासः वर्तते। भूश्च वाश्च इति भुवौ आदिश्च आदिश इति आदि भुवौ आदि येषां ते भुवादयः। एवं रूपेण अत्र समासः वर्तते। एकः अत्र आदिशब्दः भू इत्यनेन सम्बद्धः द्वितीयश्च वा इत्यनेन सम्बद्धः। तेन भू प्रभृतयः वा सदृशाः भ्वादिगण पठिताः धातुसंज्ञकाः भवन्ति इति एतस्य सूत्रस्य अर्थः सम्भवति। तदेव स्मारयति भाष्यकारः। अत्र आदिशब्दः व्यवस्थायां वर्तते। प्रथमः आदिशब्दः यदथा देवतादीन् समुपविष्टान् आह देवदत्तादयः आनीयन्ताम्। यथा देवदत्तादयः अनेके सखायः सहैव उपस्थिताः वर्तन्ते तथा कश्चन यः
अन्येषां नामानि न जानाति सः तत्र प्रेष्यते, सः तत्र देवदत्तादीन् संविष्टान् तत्र कथयति। देवदत्तः देवदत्तादयः आनीयन्ताम् इत्युक्ते सर्वेपि आनीयन्ते। एवमेव ते उत्थाप्य आनीयन्ते। अस्ति तत्र द्वितीयः यः आदिशब्दः सः प्रकारवाची वर्तते, अस्ति प्रकारे वर्तते। तद्यथा देवदत्तादयः आढ्याः विरूपाः दर्शनीयाः पक्षवन्तः। देवदत्तादयः आढ्याः, आढ्याः नाम धनिनः, अभिरूपाः, तेषां रूपं शोभनं वर्तते। अभिरूपाः एवं तत्र तेषां स्वरूपं दर्शयति। अभिरूपाः इत्यनेन दर्शनीयाः, द्रष्टुं योग्याः, पक्षवन्तः। तेषां केशविन्यासः उचितः वर्तते, शोभनीयः वर्तते इति पक्षवन्तः। अत्र देवदत्तप्रकाराः इति गम्यते। अत्र देवदत्तस्य ये प्रकाराः भेदाः वर्तन्ते ते अत्र दर्शिताः सन्ति। अत्र आदिशब्दस्य प्रत्येकं योगः, प्रत्येकं चादिशब्दः परिसमाप्यते। द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकं विसम्पद्यते। एवं भुवादयो धातवः इत्यत्र भुवौ इत्यत्र द्वन्द्वः, तस्य अनन्तरम् आदिशब्दः पठितः, तर्हि तस्य सम्बन्धः भू इत्यनेनापि भवति, वा इत्यनेना भवति। तेन भ्वादयः वादयः इति रूपं निषेध्यते। प्रत्येकं चादिशब्दः परिसमाप्यते। वादयः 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 एवं स्वरूपं। तद् यथा तावत् क्रियावचनो धातु इत्येषु पक्षः, तदा भू इत्यस्य य आदिशब्दः स व्यवस्थायां वर्तते, वा इत्यत्र आदिशब्दः प्रकारे वर्तते। एवं भू इत्येवादयः वा इत्येवं प्रकाराः धातुसंज्ञकाः भवन्ति इति सूत्रस्य अर्थः प्रतीयते। तथैव भाष्यकारः व्याख्याति तदा भू इत्यत्र य आदिशब्दः स व्यवस्थायां वर्तते, वा इत्यत्र च आदिशब्दः स प्रकारे वर्तते। भू इत्येवम् आदयः वा इत्येवं प्रकाराः धातुसंज्ञकाः भवन्ति इति कश्चन अर्थः एतस्य आयाति। किन्तु यदा भाववचनात् धातुः इति पक्षः स्वीक्रियते तदा किं भवति? तदा भू इत्यत्र आदिशब्दः सः प्रकारे वर्तते, वा इत्यत्र आदिशब्दः भू इत्येवं प्रकारः इत्यर्थे वर्तते। तेन अत्र अर्थः भविष्यति, अत्र वा अत्र वा प्रभृतयः भू इत्येवं प्रकाराः ये धातुसंज्ञकाः वर्तन्ते, नहीं तो भू इत्येवं प्रकाराः वा सदृशाः या वा सदृशाः भू इत्येवं प्रकाराः ये क्रियावचनाः तेषां धातुसंज्ञा भवति उच्यते। यदि तर्हि लक्षणं क्रियते नेदादिं पाठः कर्तव्यः। अत्र यथा लक्षणं क्रियते भवता तर्हि इदानीम् एवं भूतः यः पाठः वर्तते सः पाठः न करणीयः। उच्यते क्रियावचन इति कर्तव्यस्य करणीयः। किं प्रयोजनम् अत्र वर्तते? अर्थात् व्यवस्था वाच्यादि शब्दस्य तत्र प्रयोजन विषये अत्र प्रश्नः वर्तते। भुवादि पाठः किम् अर्थः वर्तते? भुवादि पाठस्य आवश्यकता नास्ति, क्रियावचनः धातु इत्यनेनैव सिद्धं भविष्यति। उच्यते भुवादि पाठः प्रातिपदिकाणवयति इत्यादिनिवृत्त्यर्थः। अत्र भुवादिगणपठितत्वे सति क्रियावाचित्वं धातोर्लक्षणम् अत्र उक्तं वर्तते। तस्य कारणं किं वर्तते? यत् प्रातिपदिकपाठः एवमर्थं वर्तते, एतदर्थं वर्तते यत् प्रातिपदिकः ये शब्दः यत्र णिचि सति
आणवयति वट्टयति इत्यादि ये प्रयोगाः भवन्ति तेषां तत्र ग्रहणं बाधित्वेन न भवेत् इति कृत्वा अत्र एतेषां पाठः तथा क्रियते। प्रातिपदिकादि प्रातिपदिक प्रातिपदिक आणवयति वट्टयति इत्यादि निवृत्त्यर्थः एषः पाठः वर्तते। प्रातिपदिक निवृत्त्यर्थम् आणवत्यादि निवृत्त्यर्थः केचित् केषाञ्चित् तत्र केषाञ्चित् विषये अत्र इत्थं भवति विचारः यत् के पुनः आणवत्यादयः आणवयति वट्टति वड्ढयति एवं रूपेण एते प्रकाराः वर्तन्ते। अत्र एकः अपरोऽपि विचारः भवति स्वरानुबन्ध ज्ञापनाय च पाठः कर्तव्यः। एतस्य निश्चयः स्वराननुबन्धाश्च ज्ञास्यामि नहि अन्तरे पाठं स्वरः अनुबन्धः वा शक्यः विज्ञातुम्। एवम् अत्र स्वरानुबन्ध ज्ञापनाय च पाठः कर्तव्यः। एतस्य किं तात्पर्यम्? स्वरानुबन्धाश्च ज्ञास्यामि तो स्वराणाम् अनुबन्धस्य यत्र विचारः तत्र वर्तते। यदा अनुदात्तेत् धातुः उदात्तेत् धातुः स्वरितेत् धातुः उदात्तः अनुदात्तः स्वरितः एते अनुबन्धः तत्र भवन्ति। तेषां तत्र आवश्यकता भवति। यदा कश्चन धातुः स्वरितेत् भवति स उभयपदी भवति। यदा स अनुदात्तेत् भवति तर्हि आत्मनेपदी भवति। यदा स उदात्तेत् भवति तर्हि तत्र तो उदात्तेत् भवति तर्हि स ह्रस्वैपदी भवति। तो एवं अत्र स्वरवानुज्ञानाय एतेषां धातूनां तथा पाठः करणीयः। ये तु एते न्यायविकरणाः उदात्ताः अनुबन्धकाः पठ्यन्ते तेषां पाठः शक्यः कर्तुम् इति कस्यचित् प्रश्नः। एते विकरणाः ये सन्ति शब्दप्रभृतयः न्यायविकरणाः न्यायविकरणानां तेषां तथा विधानाय तथा सूत्र स्वरूपादि विधानाय तत्क्षेत्रम् आवश्यकं वर्तते। अतः स्वराणां ये अनुबन्धाः यथा पूर्वमस्माभिः कथिताः तेषामपि ग्रहणं स्यात्। एतदर्थम् एतत् सूत्रं करणीयं भवति। नहि अन्तरेण पाठं स्वरानुबन्धः वा शक्यः विज्ञातुं यदा तत्र पाठं विना स्वराः अनुबन्धाः एतेषां विधानं सम्यक् रूपतया न भवितुमर्हति। एवं एतादृशः विचारः। ये त्वेते न्यायविकरणाः उदात्ताः अननुबन्धकाः पठ्यन्ते तेषां पाठः शक्यः कर्तुम्। एवं भूताः सन्ति ये न्यायविकरणाः उदात्ताः सन्ति अननुबन्धकाः पठ्यन्ते तेषां पाठः शक्यः। तेषां पाठः अत्र न स्यात्। उच्यते एतेषामपि अवश्यम् आणवयति इत्यादिवृत्त्यर्थः पाठः कर्तव्यः। एतेषामपि यद् तेषाम् अपाठे निवृत्तिपरायणः स्यादिवत् स्यात् तस्मात् अत्र आणवत्यादीनां विशेषणं तत्र प्राप्तिर्वर्तते। अतः एतेषाम् अवश्य प्राप्यमाण अवश्यम् आणवत्यादि निवृत्त्यर्थः। एवं एतेषामपि आणवत् इत्यादि निवृत्त्यर्थं पाठः स्वीकरणीयः। तेषाम् अपाठे निवृत्तिः आणवत्यादिवत् तस्मात् आणवत् इत्यादिषामपि निवृत्तिः यथा स्यात् तन्मध्ये कस्यापि प्रक्षेपः न भवेत् इति कृत्वा एतादृशं स्वीकरणीयम्। भाष्यकारः कथयति वस्तुतः न कर्तव्यः। शिष्टप्रयोगात् आणवत्यादीनां निवृत्तिः। अत्र पाठस्यापि पाठस्य कथनं अर्थात् भ्वादिगण पठितत्वम् इत्यस्यापि कथनस्य आवश्यकता नास्ति। शिष्टप्रयोगात् आणवत्यादीनां निवृत्तिः अर्थात्
कारणं वर्तते यतोहि अस्माकं पक्षः अस्ति यत् प्रयुक्तानाम् अन्वाख्यानं न प्रयुक्तानां येषां प्रयोगः वर्तते तेषामेव आख्यानं तत्र अन्वाख्यानं क्रियते येषां प्रयोगः नास्ति तेषाम् अन्वाख्यानं न भवति प्रयुक्तानाम् अन्वाख्यानं न प्रयुक्तानां तर्हि आणवत् इत्यादि शब्दाः तत्तद्धातुरूपेण कुत्रापि तत्र शिष्टैः प्रयुक्ताः न सन्ति भवतु नाम तत्र प्रादिग्रन्थे स्वादिग्रन्थे वा येषां तत्र स्वरूपनिर्धारणं भवेत् किन्तु तेषां तथा प्रयोगः शास्त्रे न भवति शिष्टप्रयोगात् आणवत्यादीनां निवृत्तिः यदा शिष्टप्रयोगस्य ग्रहणं क्रियते तो शिष्टप्राणवित्यादीनां निवृत्तिर्भविष्यति स च अयं शिष्टप्रयोगः अवश्यमेव करणीयः अर्थात् उपास्य इत्यस्य अवश्यमेव करणीयः येऽपि षष्ठ्यन्ते येऽपि पठ्यन्ते तेषामपि विपर्यासनिवृत्त्यर्थः येषां पाठः वर्तते तत्र तेषां विपर्यासः न भवेत् एतदर्थमपि तस्य पाठस्य आवश्यकता तत्र कृता वर्तते ये पठ्यन्ते तेषां विपर्यासनिवृत्त्यर्थः येषां पाठः वर्तते तेषां विपर्यासनिवृत्त्यर्थः वर्तते लोके हि कृष्यर्थे कसिं प्रयुज्यते कस इति धातु लोके तत्र कृषि पदार्थविषये प्रवर्तते अस्माकं तत्र एवं अत्र लोके हि कृष्यर्थे कसिं प्रयुज्यते कसि धातु लोके तत्र कृष्यर्थे दृश्यर्थे च दिशिं दृश्यर्थे तत्र दिस् धातु प्रयोगः भवति एवं तेषां धातूनां तत्तदर्थविशेषे प्रयोगस्य नियमस्य सत्त्वात् भुवादेव धातु इत्यत्र भुवादयः इत्यपि पठनीयः तेन अत्र क्रियावाचिनो भुवादेव धातुसंज्ञा स्युः इत्यर्थः एतस्य सूत्रस्य निष्पद्यते इत्थम् एतस्य सूत्रस्य व्याख्यानम् अत्र सम्पद्यते यतोहि द्वितीयसूत्रस्य भिन्नः विचारः इति कृत्वा अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारत।